यशस्वी संतान की कामना हेतु श्री गोपाल सहस्र नाम स्तोत्र का नित्य पाठ अत्यंत प्रभावशाली है। हाथ में जल लेकर पाठ का विनियोग करें। ओम अस्य श्री गोपाल सहस्र नाम स्तोत्र मंत्रस्य श्री नारद ऋषिः अनुष्टुप् छन्दः श्री गोपालो देवता कामो बीजं माया शक्तिः चंद्रः कीलकं श्री कृष्ण चंद्र रूप संतान फल प्राप्तये श्री गोपाल सहस्र नाम पाठे विनियोगः। इसके पश्चात करन्यास तथा हृदयादि न्यास करें। अंगूठे से लेकर अपनी छोटी उंगली तक एक एक करके स्पर्श करते जाएं और ये मंत्र बोलते रहें। ओम क्लाम अंगुष्ठाभ्याम नमः, ओम क्लीं तर्जनीभ्याम नमः, ओम क्लूं मध्यमाभ्याम नमः, ओम क्लैं अनामिकाभ्याम नमः, ओम क्लौं कनिष्ठिकाभ्याम नमः, ओम क्लः करतलकरपृष्ठाभ्याम नमः। इसके पश्चात हृदयादिन्यास करें तथा मंत्रों में शरीर के जिन अंगों का नाम लिया गया है उनका स्पर्श करें। ओम क्लां हृदयाय नमः, ओम क्लीं शिरसे स्वाहा, ओम क्लूं शिखायै वषट्, ओम क्लैं कवचाय हुम्, ओम क्लौं नेत्रत्रयाय वौषट्, ओम क्लः अस्त्राय फट्। इसके पश्चात ध्यान करें। अथ ध्यानम् कस्तूरी तिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणि फुल्लेन्दीवरकान्तिमिन्दुवदनं बर्हावतं सप्रियं श्रीवत्साङ्कमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कलवेणुवादनपरं दिव्याङ्गभूषं भजे। श्रीगोपाल सहस्रनाम स्तोत्रम्। ओम क्लीं देवः कामदेवः कामबीजशिरोमणिः श्रीगोपालो महीपालः सर्ववेदाङ्गपारगः धरणीपालको धन्यः पुण्डरीकः सनातनः गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसुः मत्स्यो भीमः कुहुर्भर्ता हर्ता वाराहमूर्तिमान् नारायणो ऋषिकेशो गोविन्दो गरुडध्वजः गोकुलेन्द्रो महाचन्द्रः शर्वरिप्रियकारकः कमलामुखलोलाक्षः पुण्डरीकशुभावः दुर्वासाः कपिलो भौमः सिन्धुसागरसङ्गमः गोविन्दो गोपतिर्गोत्रः कालिन्दीप्रेमपूरकः गोपस्वामी गोकुलेन्द्रो गोवर्धनवरप्रदः नन्दादिगोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः गजगामी गजोद्धारी कामी कामकलानिधिः कलङ्करहितश्चन्द्रो बिम्बाश्यो बिम्बसत्तमः मालाकारः कृपाकारः कोकिलास्वरभूषणः रामो नीलाम्बरो देवो हलिदुर्दममर्दनः सहस्राक्षपुरीभेत्ता महामारी विनाशनः शिवः शिवतमोभेत्ता बलारातिप्रपूजकः कुमारी वरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरो राधापतिरुदारधी श्रीपतिः श्रीनिधिः श्रीमान् मापतिः प्रतिराजः वृन्दापतिः कुलग्रामी धामी ब्रह्मसनातनः रेवतीरमणो रामश्चञ्चलश्चारुलोचनः रामायण शरीरोऽयं रामी रामः श्रियः पतिः शर्वरः शर्वरीशर्वः सर्वत्र शुभदायकः राधा राधयितो राधी राधा चित्तप्रमोदकः राधारति सुखोपेतो राधा मोहन तत्परः
राधा वशीकरो राधा हृदयाम्बोज षट्पदः राधालिङ्गन सम्मोहो राधा नर्तन कौतुकः राधा संजात संप्रीति राधा कामफलप्रदः वृन्दापतिः कोशनिधिः कोकशोकविनाशकः चन्द्रापतिश्चन्द्रपतिश्चण्डकोदण्डभञ्जनः रामो दाशरथी रामो भृगुवंशसमुद्भवः आत्मा रामो जितक्रोधो मोहो मोहान्धभञ्जनः वृषभानुर्भवो भावः काश्यपिः करुणानिधिः कोलाहलो हलीहाली हेली हलधरप्रियः राधामुखाब्जमार्तण्डो भास्करो रविचो विदुः विधिर्विधाता वरुणो वारुणो वारुणिप्रियः रोहिणी हृदयानन्दी वसुदेवात्मजो बली नीलाम्बरो रोहिणेयो जरासन्धवधो मलः नागो नवाम्भो विरुदो वीरहा वरदो बली गोपथो विजयी विद्वान् शिपिविष्टः सनातनः परशुरामवचोग्राही वरग्राही श्रगालः दमघोषोपदेष्टा च रथग्राही सुदर्शनः वीरपत्नी यशस्त्राता जराव्याधिविघातकः द्वारकावासतत्त्वज्ञो हुताशनवरप्रदः यमुनावेगसंहारी नीलाम्बरधरः प्रभु विभुशरासनो धन्वी गणेशो गणनायकः लक्ष्मणो लक्षणोर्लक्ष्यो रक्षो वंशविनाशनः वामनो वामनीभूतो वमनो वमनारुह यशोदानन्दनः कर्ता यमलार्जुनमुक्तिदः उलूखली महामानी दामबद्धाह्वयि समी भक्तानुकारी भगवान् केशवोचलधारकः केशिहा मधुहा मोही वृषासुरविघातकः अघासुरविनाशी च पूतना मोक्षदायकः कुब्जा विनोदी भगवान् कंशमृत्युर्महामखी अश्वमेधो वाजपेयो गोमेधो नरमेधवान् कन्दर्पकोटिलावण्यश्चन्द्रकोटिषुशीतलः रविकोटिप्रतीकाशो वायुकोटिमहाबलः ब्रह्मा ब्रह्माण्डकर्ता च कमलावाञ्छितप्रदः कमला कमलाक्षश्च कमलामुखलोलुपः कमलाव्रतधारी च कमलाभः पुरन्दरः सौभाग्याधिकचित्तोऽयं महामायी महोत्कटः तारकारीश्वरत्राता मारिचक्षोभकारकः विश्वामित्रप्रियोदान्तो रामो राजीवलोचनः लङ्काधिपकुलध्वंसी विभीषणवरप्रदः सीतानन्दकरो रामो वीरो वारिधिबन्धनः खरदूषणसंहारी शाकेतपुरवासनः चन्द्रावलीपतिः कूलः केशी कञ्चवधोमरः माधवो मधुहा माध्वी माध्विको माधवो मधुः मुञ्जाटवी गाहमानो धेनुकारर्धरात्मजः वंशीवटविहारी च गोवर्धनवनाश्रयः तथा तालवनोद्देशी भाण्डीरवनशङ्खः तृणावर्तकथाकारी वृषभानुसुतापति राधाप्राणसमो राधा वदनाब्जमधुव्रतः गोपीरञ्जनदैवज्ञो लीलाकमलपूजितः क्रीडाकमलसन्दोहो गोपिकाप्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गी रङ्गमहीरुह कामः कामारिभक्तोऽयं पुराणपुरुषः कविः नारदो देवलो भीमो बालो बालमुखाम्बुजः अम्बुजो ब्रह्मसाक्षी च योगी दत्तवरो मुनिः ऋषभः पर्वतो ग्रामो नदी पवनवल्लभः पद्मनाभः सुरज्येष्ठो ब्रह्मा रुद्रो हि भूषितः गणानां त्राणकर्ता च गणेशो ग्रहिलो ग्रही गणाश्रयो गणाध्यक्षः क्रोडीकृतजगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मथुरावल्लभोधुरी भ्रमरः कुन्तली कुन्ती सुतरक्षी महामखी यमुनावरदाता च काश्यपस्य वरप्रदः शङ्खचूडवधोद्दामो गोपीरक्षणतत्परः पञ्चजन्यकरो रामी त्रिरामी वनजोजयः फाल्गुनः फाल्गुनशखो विराधवदकारकः रुक्मिणीप्राणनाथश्च सत्यभामाप्रियङ्करः कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अङ्कुशो भूसुरो भामो भामको भ्रामको हरिः सरलः शाश्वतो वीरो यदुवंशी शिवात्मकः प्रद्युम्नो बलकर्ता च प्रहर्तादित्यः प्रभुः महाधनो महावीरो वनमाला विभूषणः तुलसीदामशोभाढ्यो जालन्धरविनाशनः शूरः सूर्यो मृकण्डश्च भास्करो विश्वपूजितः रविस्तमोहा वह्निश्च वाडवो वडवानलः दैत्यदर्पविनाशी च गरुडो गरुडाग्रजः गोपीनाथो महीनाथो वृन्दानाथो वरोधकः प्रपञ्ची पञ्चरूपश्च लतागुल्मश्च गोपतिः गङ्गा च यमुनारूपो गोदावेत्रवती तथा कावेरी नर्मदा तापी गण्डकी सरयुस्तथा राजसस्तामशः सत्त्वी सर्वाङ्गी सर्वलोचनः सुधामयो मृतमयो योगिनी वल्लभः शिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्णुः सचीपतिः वंशी वंशधरो लोको विलोको मोहनाशनः रवरावो रवो रावो बालो बालबलाहकः शिवो रुद्रो नलो नीलो लाङ्गलीलाङ्गलाश्रयः पारदः पावनो हंसो हंसारूढो जगत्पतिः
मोहिनी मोहनो मायी महामायो महामखी वृषो वृषाकपिः कालः काली दमनकारकः कुब्जा भाग्यप्रदो वीरो रजकक्षयकारकः कोमलो वारुणो राजा जलजो जलधारकः हारकः सर्वपापघ्नः परमेष्टि पितामहः खड्गधारी कृपाकारी राधारमण सुंदरः द्वादशारण्यसंभोगी शेषनागफणालयः कामश्यामः सुखः श्रीदः श्रीपतिः श्रीनिधिकृति हरिर्हरो नरो नारो नरोत्तम इषुप्रियः गोपाली चित्तहर्ता च कर्ता संसारतारकः आदिदेवो महादेवो गौरी गुरुरनाश्रयः साधुर्मधुर्विदुर्धाता भ्राता क्रूरपरायणः रोलम्बी च हयग्रीवो वानरारिर्वनाश्रयः वनं वनी वनाध्यक्षो महावन्द्यो महामुनिः श्यमन्तकमणिप्राज्ञो विज्ञो विघ्नविघातकः गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रियः वर्धन्यो वर्धनो वर्धी वार्धिन्यः सुमुखप्रियः वर्धितो वृद्धको वृद्धो वृन्दारकजनप्रियः गोपालरमणी भर्ता शाम्बकुष्ठविनाशनः रुक्मिणीहरणः प्रेम प्रेमी चन्द्रावलीपतिः श्रीकर्ता विश्वभर्ता च नरो नारायणो बली गणो गणपतिश्चैव दत्तात्रेयो महामुनिः व्यासो नारायणो दिव्यो भव्यो भावुकधारकः स्वश्रेयसं शिवं भद्रं भावुकं भविकं शुभम् शुभात्मकः शुभशास्ता प्रशास्ता मेघनादः ब्रह्मण्यदेवो दीनानामुद्धारकरणः क्षमः कृष्णः कमलपत्राक्षः कृष्णः कमललोचनः कृष्णः कामी सदा कृष्णः समस्तप्रियकारकः नन्दो नन्दी महानन्दी मादी मादनकः किली मिली हिली गिली गोली गोलो गोलालयो गुली गुग्गुली मारकी शाखी वटः पिप्पलकः कृति म्लेच्छः कालहर्ता च यशोदायश एव च अच्युतः केशवो विष्णुर्हरिः सत्यो जनार्दनः हंसो नारायणो लीलो नीलो भक्तिपरायणः जानकीवल्लभो रामो विरामो विघ्ननाशनः सहस्रांशुर्महाभानुर्वीरबाहुर्महोदधिः समुद्रोब्धिरकूपारः पारावारः सरित्पतिः गोकुलानन्दकारी च प्रतिज्ञापरिपालकः सदा रामः कृपारामो महारामो धनुर्धरः पर्वतः पर्वताकारो गयो गेयो द्विजप्रियः कम्बलाश्वतरो रामो रामायणप्रवर्तकः द्यौर्दिवो दिवसो दिव्यो भव्यो भाविभयापहः पार्वती भाग्यसहितो भ्राता लक्ष्मीविलासवान् विलासी साहसी सर्वी गर्वी गर्वितलोचनः मुरारिर्लोकधर्मज्ञो जीवनो जीवनान्तकः यमो यमादिर्यमनो यामी यामविधायकः वंशुली पांशुली पांशुः पाण्डुरर्जुनवल्लभः ललिता चन्द्रिका माली माली मालाम्बुजाश्रयः अम्बुजाक्षो महायक्षो दक्षश्चिन्तामणिः प्रभुः मणिर्दिनमणिश्चैव केदारो बदराश्रयः बदरीवनसम्प्रीतो व्यासः सत्यवतीसुतः अमरारिनिहन्ता च सुधा सिन्धुर्विधूदयः चन्द्रो रविः शिवः शूली चक्री चैव गदाधरः श्रीकर्ता श्रीपतिः श्रीदः श्रीदेवो देवकीसुतः श्रीपतिः पुण्डरीकाक्षः पद्मनाभो जगत्पतिः वासुदेवो प्रमेयात्मा केशवो गरुडध्वजः नारायणः परं धाम देवदेवो महेश्वरः चक्रपाणिः कलापूर्णो वेदवेद्यो दयानिधिः भगवान् सर्वभूतेषु गोपालः सर्वपालकः अनन्तो निर्गुणोऽनन्तो निर्विकल्पो निरञ्जनः निराधारो निराकारो निराभासो निराश्रयः पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः क्षणावनिः सार्वभौमो वैकुण्ठो भक्तवत्सलः विष्णुर्दामोदरः कृष्णो माधवो मथुरापतिः देवकी गर्भसम्भूतो यशोदावत्सलो हरिः शिवः शङ्कर्षणः शम्भुर्भूतनाथो दिवस्पतिः अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रवः निर्वाणनायको नित्यो नीलजीमुतसन्निभः कलाक्षयश्च सर्वज्ञः कमलारूपतत्परः ऋषिकेशः पीतवासो वसुदेवप्रियात्मजः नन्दगोपकुमारार्यो नवनीताशनः प्रभुः पुराणपुरुषः श्रेष्ठः शङ्खपाणिः सुविक्रमः अनिरुद्धश्चक्ररथः शार्ङ्गपाणिश्चतुर्भुजः गदाधरः सुरार्तिघ्नो गोविन्दो नन्दकायुधः वृन्दावनचरः शौरिर्वेणुवाद्यविशारदः तृणावर्तान्तको भीमो साहसो बहुविक्रमः शकटासुरसंहारी बकासुरविनाशनः धेनुकासुरसङ्घातः पूतनारिर्नकेशरी पितामहो गुरुः साक्षी प्रत्यगात्मा सदाशिवः अप्रमेयः प्रभुप्राज्ञो प्रतर्क्यः स्वप्नवर्धनः धन्यो मान्यो भवो भावो धीरः शान्तो जगद्गुरुः अन्तर्यामीश्वरो दिव्यो दैवज्ञो देवतागुरुः क्षीराब्धिशयनो धाता लक्ष्मीवान् लक्ष्मणाग्रजः
धात्रीपतिरमेयात्मा चन्द्रशेखरपूजितः लोकसाक्षी जगच्चक्षुः पुण्यचारित्रकीर्तनः कौटिमन्मथ सौन्दर्यो जगन्मोहनविग्रहः मन्दस्मिततमो गोपो गोपिकापरिवेष्टितः फुल्लारविन्दनयनश्चाणुरान्ध्रनिषूदनः इन्दीवरदलश्यामो बर्हि बर्हावतंसकः मुरलीनिनदाह्लादो दिव्यमाल्याम्बराश्रयः सुकपोलयुगः शुभ्रुयुगलः सुललाटकः कम्बुग्रीवो विशालाक्षो लक्ष्मीवान् शुभलक्षणः पीनवक्षाश्चतुर्बाहुश्चतुर्मूर्तिस्त्रिविक्रमः कलङ्करहितः शुद्धो दुष्टशत्रुर्निबर्हणः किरीटकुण्डलधरः कटकाङ्गदमण्डितः मुद्रिकाभरणोपेतः कटिसूत्रविराजितः मञ्जीररञ्जितपदः सर्वाभरणभूषितः विन्यस्तपादयुगलो दिव्यमङ्गलविग्रहः गोपिकानयनानन्दः पूर्णचन्द्रनिभाननः समस्तजगदानन्दः सुन्दरो लोकनन्दनः यमुनातीरसञ्चारी राधामन्मथवैभवः गोपनारिप्रियोदान्तो गोपीवस्त्रापहारकः शृङ्गारमूर्तिः श्रीधामा तारको मूलकारणं सृष्टिसंरक्षणोपायः क्रूरासुरविभञ्जनः नरकासुरहारी च मुरारिर्वैरिमर्दनः आदितेयप्रियो दैत्य भीकरश्चेन्दुशेखरः जरासन्धकुलध्वंसी कञ्चारातिः सुविक्रमः पुण्यश्लोकः कीर्तनीयो यादवेन्द्रो जगन्नुतः रुक्मिणीरमणः सत्यभामा जाम्बवतीप्रियः मित्रवृन्दानाग्नचिती लक्ष्मणा समुपासितः सुधाकरकुले जातो नन्तप्रबलविक्रमः सर्वसौभाग्यसम्पन्नो द्वारकायामुपस्थितः भद्रासूर्यसुतानाथो लीलामानुषविग्रहः सहस्रषोडशस्त्रीशो भोगमोक्षैकदायकः वेदान्तवेद्यः संवेद्यो वेद्यो ब्रह्माण्डनायकः गोवर्धनधरो नाथः सर्वजीवदयापरः मूर्तिमान् सर्वभूतात्मा आर्तत्राणपरायणः सर्वज्ञः सर्वसुलभः सर्वशास्त्रविशारदः षड्गुणैश्वर्यसम्पन्नः पूर्णकामो धुरन्धरः महानुभावः कैवल्यदायको लोकनायकः आदिमध्यान्तरहितः शुद्धः सात्विकविग्रहः असमानः समस्तात्मा शरणागतवत्सलः उत्पत्तिस्थितिसंहारः कारणं सर्वकारणं गम्भीरः सर्वभावज्ञः सच्चिदानन्दविग्रहः विश्वक्सेनः सत्यसन्धः सत्यवान् सत्यविक्रमः सत्यव्रतः सत्यसंज्ञः सर्वधर्मपरायणः आपन्नार्तिप्रशमनो द्रौपदीमानरक्षकः कन्दर्पजनकः प्राज्ञो जगन्नाटकवैभवः भक्तिवश्यो गुणातीतः सर्वैश्वर्यप्रदायकः दमघोषशुतद्वेषी बाणबाहुविखण्डनः भीष्मभक्तिप्रदो दिव्यः कौरवान्वयनाशनः कौन्तेयप्रियबन्धुश्च पार्थस्यन्दनसारथी नारसिंहो महावीरः स्तम्भजातो महाबलः प्रह्लादवरदः शक्त्यो देवपूज्यो भयङ्करः उपेन्द्र इन्द्रावरजो वामनो बलिबन्धनः गजेन्द्रवरदः स्वामी सर्वदेवनमस्कृतः शेषपर्यङ्कशयनो वैनतेयरथोजयी अव्याहतबलैश्वर्यसम्पन्नः पूर्णमानसः योगेश्वरेश्वरः साक्षी क्षेत्रज्ञो ज्ञानदायकः योगिहृत्पङ्कजावासो योगमायासमन्वितः नादबिन्दुकलातीतश्चतुर्वर्गफलप्रदः सुषुम्नामार्गसञ्चारी देहस्यान्तरसंस्थितः देहेन्द्रियमनः प्राणः साक्षी चेतप्रसादकः सूक्ष्मः सर्वगतो देहि ज्ञानदर्पणगोचरः तत्त्वत्रयात्मको व्यक्तः कुण्डली समुपाश्रितः ब्रह्मण्यः सर्वधर्मज्ञः शान्तो दान्तो गतक्लमः श्रीनिवासः सदानन्दो विश्वमूर्तिर्महाप्रभुः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् समस्तभुवनाधारः समस्तप्राणरक्षकः समस्तसर्वभावज्ञो गोपिकाप्राणवल्लभः नित्योत्सवो नित्यसौख्यो नित्यश्रीर्नित्यमङ्गलः व्यूहार्चितो जगन्नाथः श्रीवैकुण्ठपुराधिपः पूर्णानन्दघनीभूतो गोपवेशधरो हरिः कलापकुसुमश्यामः कोमलः शान्तविग्रहः गोपाङ्गनाव्रतोऽनन्तो वृन्दावनसमाश्रयः वेणुवादरतश्रेष्ठो देवानां हितकारकः बालक्रीडासमासक्तो नवनीतस्य तस्करः गोपालकामिनीजारश्चोरजारशिखामणिः परं ज्योतिः पराकाशः परावासः परिस्फुटः अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः सप्तकोटिमहामन्त्रशेखरो देवशेखरः विज्ञानज्ञानसन्धानस्तेजो राशिर्जगत्पतिः भक्तलोकप्रसन्नात्मा भक्तमन्दारविग्रहः भक्तदारिद्र्यदमनो भक्तानां प्रीतिदायकः भक्ताधीनमनः पूज्यो भक्तलोकशिवङ्करः भक्ताभीष्टप्रदः सर्वभक्ताघौगनिकृन्तनः अपारकरुणासिन्धुर्भगवान् भक्ततत्परः
इति श्री सम्मोहन तंत्रे पार्वतीश्वर संवादे श्री गोपाल सहस्रनाम स्तोत्रम संपूर्णम्।